व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुक्पट्ले सम्बद्धाः समेपि विद्वांसः समेपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुक्पटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य तत्रापि उपसर्गाद्धृतिधातौ इति सूत्रस्य विचारः चलति। वयमद्य यद्व्याख्यानम् एतस्य पूर्वसञ्जातं ततः अनन्तरम् अर्थात् यणादेशादाद्गुणः इति वार्तिकात् अग्रे विचारं कुर्मः। अत्र विप्रतिषेध विषये विचारः चलति। कथं कथं विप्रतिषेधः भवति एतद्विषये एव पूर्वम् अत्र तुगागम आदाय अयं विचारः पूर्वं विचारितः। अत्रैव यणादेशात् आद्गुणः विप्रतिषेधेन भवति इति विषये विचारः प्रवर्तते। अत्र वार्तिककारः यणादेशादाद्गुणः इति वार्तिकं पठितवान्। भाष्यकारः कथयति यणादेशात् गुणः भवति विप्रतिषेधेन। यथा जानन्ति सर्वे, अन्यत्र लब्धावकाशयोः एकस्मिन् स्थले युगपत् प्रवृत्तिः तुल्यबल विरोधः इति दिशा। अत्र यणादेशस्य अवकाशः कुत्र वर्तते यत्र अन्य आदेशाः न प्रवर्तन्ते। तथा भूतं स्थलं वर्तते दध्यत्र मध्वत्र। अत्र केवलं इको यणिच् सूत्रेण यण एव प्रवर्तते, न किञ्चिदन्यत्। एवमेव खट्वेन्द्रः खट्वोदकमित्यत्र अत्रापि केवलं गुणस्यैव अवकाशः वर्तते। खट्वेन्द्रः खट्वोदकं खट्वाधनेन्द्रः खट्वाधनोदकम् अत्रैव भवति। किन्तु वृक्षोत्र इत्यत्र उभयोः प्राप्तेः स्थितिः वर्तते। कथमिति चेत् तत्र वृक्षसा अत्र प्लक्षसा अत्र इत्यवस्थायां सकारस्य ऋत्वे उत्वे वृक्ष उ अत्र प्लक्ष उ अत्र इत्यवस्थायाम् अत्र वृक्ष उ इत्यस्थले गुणः प्राप्तिः वर्तते। उ अत्र इत्यत्र यणः प्राप्तिः वर्तते। अत्र परत्वात् अत्र पूर्वं गुणः भवति, अनन्तरम् एकः पदान्तात् इति सूत्रेण पूर्वरूपे च कृते सति पृक्षोत्र इति प्रयोगौ सिद्ध्यतः। एवमेव अत्र यणादेशं परत्वात् प्रबाध्य गुणः प्रवर्तते। एवमेव अपरं वार्तिकं वर्तते ईरुः गुणवृद्धिविधयश्च। ईरुः इत्यस्य स्थलं अत्र स्वरूपं भवति। अत्र गुणवृद्धि विधिया
इरुर्गुणवृद्धिविधयः यणादेशात् भवन्ति विप्रतिषेधे। ई विधि, रु विधि, गुण विधि, वृद्धि विधि, तो एते विधयः यणादेशां प्रबाध्य भवन्ति। कथं विप्रतिषेधेन, अर्थात् परत्वात् प्रबाध्य भवन्ति। इरुरोः अवकाशः आस्तीर्णं निपूर्तः पिण्डाः। अत्र इह इत्यस्य किं तात्पर्यं वर्तते, उह इत्यस्य किं तात्पर्यं वर्तते इति तावत् अत्र ज्ञातव्यं वर्तते। अत्र किमस्ति, अत्र त्रि इति धातुः वर्तते, प्री इति धातुः वर्तते। अत्र यः अत्र ऋकारः वर्तते तस्य स्थाने अत्र किं भवति, यणः अपि प्राप्तिः भवति, इह अपि प्राप्तिः भवति। अत्र इरोः अवकाशः आस्तीर्णम्, अत्र इर् इति प्राप्नोति, उर् इति प्राप्नोति, तो आस्तीर्णम् अत्र इत्वं भवति, एवं तद् निपूर्तः अत्र उत्वं भवति। तो अत्र किं वर्तते, अत्र आस्तीर्णम् इत्यत्र आम पूर्वक स्त्री इति धातुः भवति। अत्र रि इत्यस्थाने इर् इति आदेशः प्राप्नोति। एवं अत्र प्री इत्यस्थाने अत्र उत्तम प्राप्नोति, इत्युक्तोः अत्र प्राप्तिः वर्तते। तत्र एवं यणः अपि प्राप्तिः वर्तते। कथम् इति, अत्र यः स्त्री धातुः वर्तते, अत्र अकारे परे अत्र यणः प्राप्ति भवति। तं प्रबाध्य अत्र ईत्वे सति अत्र आस्तीर्णम् इति भवति। एवं अत्र पुर् इति आदेशे वृद्धौ च सत्याम् आपूर्ताः पिण्डाः इत्यत्र निपूर्ताः पिण्डाः इत्येव रूपेण अत्र प्रवर्तते। इत्थम् एतेषां स्वरूपं वर्तते। अत्र क्षम्यताम्, अत्र केवलम् ईत्व उत्वयोः केवलं प्राप्तिः भवति आस्तीर्णम् इत्यत्र। ईत्वस्य प्राप्तिः, उत्वस्य प्राप्तिः। आस्तीर्णम् ईत्वस्य, पूर्त्वम् इत्यत्र, निपूर्तः इत्यत्र उत्वस्य प्राप्तिः भवति। दीर्घे च कृते सति आस्तीर्णं निपूर्तं भवति। अत्र आङ्पूर्वक स्त्री धातोः, निपूर्वक प्री धातोः अत्र क्ता प्रत्ययः, तेन एते प्रयोगाः सिद्ध्यन्ति। यणादेशस्य अवकाशः वर्तते चक्रतुः चक्रुः इत्यत्र। इह उभयं प्राप्नोतु दूरे ह्यथवा जगुरिहि मित्रावर्णौ ततुरिहि कीरति गीरति इत्यत्र। कथमिति, यथा ह्यथ्वा, अत्र दूरे ह्यथ्वा जगुरि, अत्र ग्री धातु, अत्र की प्रत्यय ग्री की इति भवति। लिट्वद्भावात् द्वित्वादिकार्ये सति अत्र जाग्री इ इति भवति। अत्र जाग्री इ इत्यवस्थायाम् अत्र ग्री स्थाने इत्वस्यापि प्राप्तिः वर्तते, उत्तस्यापि प्राप्तिः वर्तते, अथ च यणः अपि प्राप्तिः वर्तते। किन्तु अत्र यणं प्रबाध्य अत्र उत्तम भवति। एवं ततुर् इत्यत्रापि वर्तते। अत्र आद्रिगमहनः इति सूत्रेण अत्रापि की प्रत्ययः अथवा किं प्रत्ययः, तत्रापि लिट्वद्भावात् द्वित्वादिकार्ये सति अत्र त्रि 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 इ इत्यवस्थायाम् अत्र यणः प्राप्तिः वर्तते, उत्तस्य प्राप्तिः वर्तते।
एवं कीरति गिरते क्री धातु ग्री धातु अतः लट् तिप् तत्र लट् ति श प्रत्यय तुदादिभ्यः श इति श प्रत्यय श इत्यत्र अ इति भवति। तो क्री आति ग्री आति इत्यवस्थायाम् इत्वस्य प्राप्तिः वर्तते यणः अपि प्राप्तिः वर्तते। अत्र यणं प्रबाध्य त्रित्वे रपरे च कृते सति किरति गिरति इति रूपौ इति प्रयोगो सिद्ध्यतः। एवं गुणवृद्ध्योः अवकाशः अत्र चेता इति गौ इति चेता अत्र ची चयने धातु अत्र त्रिच प्रत्ययः अत्र गुणः भवति सार्वधातुकार धातु इति सूत्रेण तेन चेता इति भवति। गौ इत्यत्र गोतोणि इत्यनेन अत्र तत्र औत्वं भवति। एवं यणादेशस्य तत्र चक्रुतो चक्र इति स्वरूपं वर्तते। चयनं चायकः लवनं लावकः इत्यत्र। तो ची धातु यदा तत्र णौर् प्रत्ययः तथा ची अक इति स्वरूपं जायते। यदा ल्युट् प्रत्ययः तदा ची अन इति स्वरूपं जायते। अत्र ची अक इत्यवस्थायाम् अत्र अचोण् इति वृद्धेः प्राप्तिः वर्तते। ची अन इत्यत्र सार्धातुकार धातु गुणस्य प्राप्तिः वर्तते। तथैव अत्र लवनं पवन इत्यत्रापि अत्र यणः अपि प्राप्तिः वर्तते। यणं प्रबाध्य अत्र गुण वृद्ध्यौ भवतः तेन चयनं चायकः लवनं लाभकः इति प्रयोगद्वयस्य सिद्धिः भवति। एवं रूपेण अत्र तादृशः विचारः वर्तते। अग्रे तावत् वार्तिकं भवति फलोप धातु प्रातिपदिक प्रत्यय समासान्तोदात्तोदात्त निवृत्ति स्वराः एकादेशाच्च। फलोप धातु प्रातिपदिक प्रत्यय समासान्तोदात्तोदात्त निवृत्ति स्वराः एकादेशाच्च यणादेशाच्च भवन्ति विप्रतिषेधे। अर्थात एकादेशम यणादेशम तत्र परत्वात् प्रबाध्य फलोपः एवमेव तत्र धातुस्वरः प्रातिपदिकस्वरः प्रत्ययस्वरः उदात्त निवृत्तिस्वरः एते तत्र कार्यविशेषाः भवन्ति। तत्र पृथक् पृथक् तेषां विचारः क्रियते। यथा फलोपस्य विचारः गर्गस्यापत्यं पुमान् गार्ग्यः वत्सस्य अपत्यं पुमान् वात्स्यः इति रूपं भवति। अत्र गर्ग शब्दात् वत्स शब्दात् गर्गादिभ्यो य इति सूत्रेण य प्रत्ययः गर्ग य वत्स य इत्यवस्थायाम् अत्र इत्वात् तते शचामादे इति सूत्रेण आदिवृद्धौ सत्यां गार्ग य वात्स य इत्यवस्थायाम् अत्र यचिभौ सूत्रेण अत्र यकारादि सर्वनामस्थान भिन्न स्वादि प्रत्यय परे अत्र गार्ग इत्यस्य वात्स इत्यस्य बहुसंज्ञा भवति। अनन्तरं यस्येति चेति सूत्रेण गार्ग अत्र ग घटकस्य अकारस्य वात्स इति स घटकस्य अकारस्य भसंज्ञकस्य अत्र लोपः भवति। तेन अत्र गार्ग्य वात्स्य स्वादिकार्ये सति गार्ग्यः वात्स्यः भवति। अत्र किं भवति अत्र केवलं भलोपस्यैव अवकाशः कस्यचित् अन्यस्य प्राप्तिर्नास्ति। एवं तत्र एकादेश यणादेशयोः अवकाशः वर्तते। दधीन्द्रः मधूदकं दध्यत्रं मध्वत्र दधीन्द्रः मधूदकम् इत्यत्र दीर्घैकादेशस्य उदाहरणं वर्तते। दध्यत्र मध्वत्र यणः उदाहरणं वर्तते। अग्रे तावत् एकः एवं भूतः प्रयोगः यत्र उभयोः प्राप्तिः वर्तते। कश्च एवं भूतः प्रयोगः दाक्षी दाक्षायणः प्लाक्षी प्लाक्षायणः। कथम् अत्र दाक्षी शब्दः वर्तते। अत्र दाक्षी इति शब्दात्
दक्षस्य अपत्या स्त्री इति विग्रहः वर्तते। अत्र अत इति ई कृते सति आदिवृद्धौ सत्यां दाक्षी इति रूपं भवति एवं प्लाक्षी इति रूपं भवति। अत्र स्त्रीत्वविवक्षाम् अत्र ङीप भवति। तत्र इतो मनुष्यजातेः इति सूत्रेण अत्र ङीष् प्रत्ययस्य प्राप्तिः भवति च तेन दाक्षी ई प्लाक्षी इत्यवस्थायाम् अत्र यणः अपि प्राप्तिः वर्धते, दीर्घस्यापि प्राप्तिः वर्धते। तो अत्र किं भवति? क्षम्यताम्, अत्र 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 किं भवति? अत्र दीर्घस्यापि प्राप्तिर्भवति, अथ च तत्र भसंज्ञकस्य यस्य लोपः अपि प्राप्तिर्भवति, इकारस्य लोपः अपि प्राप्तिर्भवति। अत्र यदा उभयोः प्राप्ति तदा अत्र एकं सूत्रं वर्तते। किं तत् सूत्रं वदामः? अत्र कथयामि तावत्। अत्र अपत्यस्य च तद्धिते नाति इति सूत्रेण अत्र स्थितिः भवति। किं तात्पर्यम् एतस्य सूत्रस्य? तावदुच्यते अत्र हलः परस्य अपत्य यकारस्य लोपत्र भवति। एवमेव अग्रे तावत् स्वरूपं वर्तते। अत्र अत्र यकारस्य लोपः भवति, तेन अत्र यस्य एवं क्षम्यतां, तत्र सवर्ण दीर्घं बाधित्वा अत्र यस्येति इत्यनेन लोपः भवति, इकारस्यापि लोपः भवति तेन यस्येति चेति सूत्रेण। अतः यस्येति चेति लोपः भवति, आपत्तिसन्धिनाति इत्यत्र गार्ग्याणः इत्यत्र भवति, क्षम्यतां तत्र। अतः अत्र यस्येति च इत्यनेन अत्र एतस्य लोपः भवति, तेन दाक्षी इति रूपं सिद्ध्यति। एवं दाक्षायणः इत्यत्रापि तथैव बोधम्, अत्रापि इकारस्य तेनैव लोपः। एवं प्लाक्षी प्लाक्षायणः इत्यत्र एकादेशस्य अवकाशः अत्र अग्रे अत्र दण्डाग्रं क्षुपाग्रम् इत्यत्र गाङ्गेयः गाङ्गः अत्र उभयोः प्राप्ति भवति। अत्र
एवं धातु स्वरस्य अवकाशः पचति पठति इत्यत्र एकादेशेणादेशयोः उभयं प्राप्नोति श्रियर्थं श्रीशा इति। अत्रापि विचारयामः। अत्र पुनः अत्र विचारः भवति दाक्षी दाक्षायणः प्लाक्षी प्लाक्षायणः इत्यत्र। तो अत्र तु किं भवति, अत्र एकादेशं बाधयित्वा अर्थात दीर्घादेशं बाधित्वा अत्र इकारस्य लोपे कृते सति दाक्षी इति भवति, प्लाक्षी इति सिद्ध्यति। अत्र कश्चन दोषः न भवति। अग्रे तावत् विचारः भिन्नः वर्तते। अचि भलोप एकादेशात् भवति विप्रतिषेधेन, अर्थात अचि परे भलोपस्य अवकाशः यथा यस्येति इति सूत्रेण पूर्वं कथितमासीत् दाक्षी दाक्षाणात् प्लाक्षी प्राक्षाण इत्यत्र एकादेशस्य अवकाशः दण्डाग्रं क्षुपाग्रम् इति वर्तते। गाङ्गेयः गाङ्गः, गाङ्गेयः गाङ्गः इत्यत्र स्वरूपं कीदृशं वर्तते। अत्र गंगा इति शब्दः, गंगा इति शब्दात् शुभ्रादिभ्यश्च इति सूत्रेण अत्र ढक् प्रत्ययः भवति। ढ इति स्थाने ए आदेशः भवति, गंगा एय इत्यवस्था वर्तते। अत्र भवसंज्ञायां सत्याम् अत्र यस्येति सूत्रेण आकारस्य अकारस्य लोपस्य प्राप्तिः वर्तते। अथ च अत्र वृद्धिरेति सूत्रेण वृद्धेः प्राप्तिः वर्तते। तो अत्र किं भवति, अत्र एकादेशं बाधित्वा अत्र भलोपे तत्र भस्याकारस्य लोपे कृते सति गाङ्गेयः इति रूपं सिद्ध्यति। एवं गाङ्गः इत्यत्र तस्मादेव गंगा शब्दात् शिवादिभ्यो अण् इति सूत्रेण अत्र अणि सति गंगा अ इति भवति। आदिवृद्धौ सत्यां गाङ्ग अ इति गाङ्ग अ इति भवति। अत्रापि सवर्णदीर्घस्य प्राप्तिः वर्तते। अथ च एकादेशस्य दीर्घस्य प्राप्तिः वर्तते। दीर्घं प्रबाध्य अत्र आकारलोपे कृते सति अर्थात् भस्य आकारस्य लोपे कृते सति अत्र गाङ्गः इति प्रयोगः सिद्ध्यति। एवमेव धातुस्वरस्य अवकाशः भवति पचति पठति इत्यत्र। कथं धातुस्वरः अत्र अवकाशः प्राप्नोति। पचति पठति इत्यत्र पच धातुः, धातुः हि सूत्रेण धातोः अन्तः उदात्तः भवति। पचति इत्यत्र ति इति यः प्रत्ययः अनुदात्तो सुपितौ इति सूत्रेण अयं तिप् प्रत्ययः अनुदात्तः भवति। एवमेव शप् प्रत्ययः सोऽपि अनुदात्तो सुपितेन अनुदात्तः भवति। तेन पच घटकः यः स्वरः उदात्तस्वरः स एव अवशिष्यते अनुदात्तं पदमेकवर्जम् इति अनुसारेण। एवं पठति इत्यापि तथैव वर्तते। एकादेश यणादेशयोः तत्र यः स्थितिः वर्तते, एकादेशः यणादेशः तत्र चक्रुतुः इत्यत्र यणादेशः चरितार्थः। एवमेव तत्र एकादेशः यथा दध्यत्र मध्वत्र इत्यत्र दधीन्द्रः मधूदकम् इत्यत्र अवकाशः वर्तते एकादेशस्य। अत्र किमस्ति, शिरर्थं श्रीशा, अत्र उभयोः प्राप्तिः वर्तते। अत्र कस्य प्राप्तिः वर्तते, अत्र श्रार्थ्याम् इत्यत्र अत्र श्री अर्थ इति स्वरूपं वर्तते। तो अत्र श्री इति श्रापाके धातु वर्तते। तो धातुस्वरेण सह उदात्तः वर्तते। एवं श्री शैणे इत्यपि धातु वर्तते, सोऽपि धातुस्वरेण उदात्तः भवति। शिरार्थम् इत्यत्र अर्थे इति पूर्वपदि प्रकृतिस्वरेण धातुस्वरेण सति अत्र श्री घटकः ईकारः उदात्तः वर्तते। यदा यणादेशः भवति तो यणादेशे सति किं भवति, उदात्त स्वरितोरेण स्वरितोनुदात्तस्य।
अर्थात उदात्तस्थानिकः स्वरितस्थानिकः यः यण् तस्मात् परः यः अनुदात्तः स स्वरितः भवति। उदात्त स्वरितोर्यणः स्वरितोनुदात्तस्य एवं रूपेण स्वरितः भवति। अर्थ इति शब्दः अन्तोदात्तः अतः अर्थघटकः यः अकारः सः अनुदात्तः वर्तते। श्री अर्थ इति श्रीघटकः इकारः उदात्तः, अर्थ इत्यत्र अकारः अनुदात्तः। यदा यण् भवति तदा अयं यण् अत्र भवति उदात्तस्थानिकः। फलतः तस्मात् परः यः अनुदात्तः स्वरः अर्थ इत्यत्र अकारघटकः अकारः सः उदात्त स्वरितोर्यणः स्वरितोनुदात्तस्य इति सूत्रेण अत्र स्वरितः भवति इति तात्पर्यं वर्तते। एवं श्रीषा इत्यत्र अत्र श्रीषा इत्यत्र यः ईश धातुः वर्तते, अत्र शी पूर्वकः ईश धातुः इगुपथज्ञा प्रीकरः इति सूत्रेण अत्र क प्रत्ययः वर्तते। अत्र श्रीः ईशा यस्य एवं रूपेण अत्र बहुव्रीहि समासः वर्तते। श्रीः ईशा यस्य इति श्रीषा एवं रूपेण बहुव्रीहि समासः। अत्र श्रीघटकः यः अत्र ईकारः वर्तते स धातुस्वरेण उदात्तः वर्तते। ईशा य अत्र तत्र यद्यपि ईश इति धातुः उदात्तः भवति किन्तु क प्रत्ययः वर्तते, तो प्रत्ययस्वरेण अत्र ईश इति अन्तोदात्तः भवति। फलतः ई घटकः यः ईकारः सः अनुदात्तः भवति। अत्र किं जायते, तत्र यदा बहुव्रीहि समासः भवति तर्हि बहुव्रीहौ प्रकृत्याः पूर्वपदम् इति रीत्या अत्र श्रीषा इति शब्दः धातुस्वरेण पूर्वपदे प्रकृति स्वर उदात्त तत्र बहुव्रीहौ प्रकृत्याः पूर्वपदम् इति सूत्रेण श्रीषा अत्र शी घटकः ईकारः उदात्तः भवति। एवं अत्र पुनः यः एकादेशः भवति सः स्वरिते वानुदात्ते पदादौ इति सूत्रेण एकदा स्वरितः भवति एकदा उदात्तः भवति। तो एवं रूपम् अत्र एतस्य स्वरूपं वर्तते। अत्र किं भवति, अत्र यदा एकादेशः स्यात् अत्र श्रीषः इत्यत्र एकादेशे सति अत्र एकादेशः अपि प्राप्नोति। एवं अत्र किं जायते, अत्र एकादेशः प्रति स्वरोऽपि प्राप्नोति। एतस्याम् अवस्थायाम् अत्र किं जायते यत् अत्र तत्र अत्र स्वरितः स्वरः भवति, एकदा एकदा उदात्त स्वरः भवति एकादेशे सति। अत्र कश्चन अपरूपी समाधान विशेषः एतस्य वर्तते। श्रियम् इच्छति इति विग्रहे अत्र किप् प्रत्यये कृते सति श्री इति शब्दः सिद्ध्यति। श्रियम् इच्छति इति श्री अत्र किप् प्रत्ययः श्री तत्र श्रीश इति भवति। क्षमतां, श्रियम् इच्छति इति इच्छायामि धातुः, श्रियम् इच्छति श्रीश किप् प्रत्यये सति। कृदुत्तर पद प्रकृतिस्वरेण अत्र तन्तोदात्ते सति अन्तोदात्तादुत्तर पदाति सूत्रेण विभक्तेः उदात्तत्वं वैकल्पिकं भवति। एवं रूपेण एतस्य स्वरस्य सिद्धिः अत्र आयाति। तो इत्थं श्रीषा इत्यत्र विचारः सञ्जातः। अग्रे तावत् प्रातिपदिक स्वर विषये अत्र चिन्तनं वर्तते। प्रातिपदिक स्वरस्य अवकाशः आम्रः शालः अत्फिषोऽन्तोदात्त इति सूत्रेण आम्रशब्दः शालशब्दः अन्तोदात्तः वर्तते। एकादेशेणादेशयोः अवकाशः यः पूर्वमुक्तः वर्तते तत्र दधीन्द्रः मधुदकं दध्यत्र मध्वत्र इति। अत्र अग्न्युदकं वृक्षार्थम् अत्र उभयोः प्राप्तिर्भवति। अग्न्युदकम् इत्यत्र अग्निशब्दः अग्निसहितम् उदकम् इति अग्न्युदकम् अत्र समानाधिकरण अर्थात् अत्र कर्मधारय समासः अत्रापि अन्तोदात्तं भवति। तेन अत्र किं भवति, समानाधिकरणाधिकारे तः तृतीया पूर्वपद उत्तरपदलोपश्च इति सूत्रेण अत्र समासः भवति। उदके केवल इति सूत्रेण अत्र पूर्वपदस्य अन्तः उदात्तः भवति।
तो एवं व्याख्यायमाने अत्र प्रातिपदिक स्वरः न प्रदर्शितः भवति। फलतः अत्र अग्निः उदकम् अत्युष्णत्वात् दाहकत्वात् यस्मिन् इति बहुव्रीहि समासात्र करणीयः भवति। तेन किं भवति, यदा अत्र अग्निउदकम् इत्यत्र बहुव्रीहि समासः क्रियते, कर्मधारय समासः न क्रियते, तदा पूर्वपद प्रकृतिस्वरेण अत्र अग्निउदकम् इत्यत्र अग्निशब्दः अन्तोदात्तः तत्र वर्तते। अथमाध्येतोः अग्निउदकम् इत्यत्र अग्निघटकः इकारः अत्र उदात्तः वर्तते। तस्य स्थाने यदा अण्यादेशः भवति उदकस्य शब्दस्य अन्तोदात्तत्वात् अत्र स्वरिता तत्र उदात्त स्वरितेन स्वरितोनुदात्तस्य इति सूत्रेण तस्य उदकघटकस्य उकारस्य स्वरितत्वम् आयाति। यदा वयं समाहार तत्र समानाधिकरण तत्पुरुषः क्रियते तर्हि तत्र तस्य अन्तोदात्तत्वात् तस्य स्वरस्य सिद्धिः अत्र न भवितुमर्हति इति विचारः अत्र वर्तते। एवम् अतएव अत्र कैयटः कथयति यत् बहुव्रीहो प्रकृत्या पूर्वपदमिति सूत्रेण प्रकृतिस्वरविधानेन प्रातिपदिकस्वरे सति यणादेशे अत्र उदात्तस्वरितोर्यणः स्वरितोनुदात्तस्य इत्यनेन स्वरितत्वं भवति। पूर्वं यदा यणि क्रियते अनन्तरं स्वरविधानं क्रियते तर्हि न सिद्ध्यति। अतः पूर्वं स्वरविधानम् अनन्तरं यण् क्रियते, तेन कार्यं सिद्ध्यति। तात्पर्यं किं वर्तते, अत्र यदा अयं समासः अस्माभिः क्रियते यत् अग्निः उदकं यस्य यस्मिन्, अग्निः उदकम् अस्मिन् यस्मिन् यस्य विषये इति बहुव्रीहि क्रियते, तदा पूर्वप्रकृतिस्वरेण अत्र अग्निशब्दस्य बहुव्रीहो प्रकृत्याः पूर्वपदमिति सूत्रेण यदा पूर्वपदस्यैव स्वरस्य स्थितिः भवति तर्हि अत्र सतिशिष्टस्वरः प्रातिपदिकस्वरः भवति। प्रातिपदिकम् अत्र अग्निः वर्तते। फलतः अग्निघटकः इकारः उदात्तः भवति। अनन्तरं किं जायते, अनन्तरं यण् भवति। तेन उदात्त स्वरितोर्यणः स्वरितोनुदात्तस्य इत्यनेन उदात्तता जायते। चेत् पूर्वं यण् क्रियते अनन्तरं स्वरविधानं क्रियते तर्हि किं स्यात् इति विचारः अत्र प्रवर्तते। यतो हि यदा पूर्वं यण् क्रियते तर्हि अस्याम् अवस्थायां किं स्यात्, तत्र यदा पूर्वं यण् भवति तदा अत्र सामान्यात् अत्र समासान्तो दात्तता स्यात्। तेन उदकघटकः यः अत्र उदके केवल, यतो हि उदके केवल इति सूत्रेण तत्र किं भवति, पूर्वपदम् अन्तोदात्तं भवति। उदके केवल इत्यत्र अकेवले उत्तरपदे इत्यनेन भवति। सामान्यरूपेण उदकशब्दः अपि अन्तोदात्तः भवति। अतः समासान्तोदात्त केवलं उदकघटकस्य ककारः अन्तोदात्तः स्यात्, सर्वं तत्र अनुदात्तं भवेत्। अस्माद्धेतोः यणे तत् अनुदात्तस्थानिकं अनुदात्तस्थानिकः यण् स्यात्, न तु उदात्तस्थानिकः। किन्तु यदा पूर्वं यण् विधानात् पूर्वं यदा बहुव्रीहो प्रकृत्या पूर्वपदे प्रकृतिस्वरेण प्रातिपदिकस्वरः सतिशिष्टस्वरः भवति, तदा यणादेशे उदात्तस्वरितोर्यणः स्वरितोनुदात्तस्य इत्यनेन तत्र उदात्तस्थानिकस्य यणः परस्य उदकघटकस्य उकारस्य अनुदात्तस्य स्वरिते सति तत्र मध्यस्वरितस्वरूपम् एतस्य अग्निउदकम् इति शब्दस्य भवति इति एतस्य तात्पर्यं वर्तते। एवमेव एतस्य समाधानम्। एवं वृक्षार्थम् इत्यत्रापि अत्र अर्थे वृक्षः अर्थः यस्य इति स्वरूपं वर्तते। अत्रापि वृक्ष अर्थ इत्यवस्थायाम् अत्र वृक्ष शब्दः यः वर्तते सः अत्र अन्तोदात्तः, एवं अर्थशब्दोऽपि अन्तोदात्तः वर्तते। तेन यदा समासात् पूर्वं सामान्येन समासान्तस्वरः भवति, अत्र अर्थघटकः थकारघटकः हकारः उदात्तः स्यात्, अन्ये सर्वे अनुदात्ताः स्युः। किन्तु अत्र यदा पूर्वम् एकादेशः क्रियते
तर्हि सः एकादेशः उदात्तः न स्यात्, स्वरितो वा न स्यात्, तर्हि कार्यद्वयं भवति। अत्र किं जायते, वैकल्पिकः उदात्तता भवति, एकदा उदात्तः भवति एकदा अनुदात्तः भवति। यदा पूर्वं पूर्वप्रतिस्वरः क्रियते तर्हि सः एकादेशः उदात्तानुदात्तस्थानिकः भवति, एवं अपदादौ वर्तते। फलतः अत्र यः एकादेशः अत्र वर्तते दीर्घरूपः एकादेशः स्वरिते वानुदात्ते पदावति सूत्रेण एकदा स्वरितः एकदा अनुदात्तः भवति, एवं रूपेण एतस्य स्वरूपं सिद्ध्यति। अग्रे तावत् अत्र वर्तते स्वरूपम् अत्र प्रत्ययस्वरस्य विषये। प्रत्ययस्वरस्य विषये अत्र चिकीर्षति इति चिकीर्षु सूत्रं वर्तते, सनासंसभिक्षु उः इति सूत्रेण उ प्रत्ययः। उभगोरपत्यं पुमान् औपगवः इत्यत्र तस्य प्रत्यये अणप्रत्ययः। एते सर्वेपि शब्दाः प्रत्ययस्वरेण अन्तोदात्तः भवन्ति। यतोहि प्रत्ययः आद्युदात्तः इति सूत्रेण प्रत्ययः आद्युदात्तः भवति। अत्र चिकीर्षुः इत्यत्र उ मात्रः प्रत्ययः, औपगवः इत्यत्रापि अमात्रः प्रत्ययः। अत्र व्यवदेशभावेन स एव आदिः इति कृत्वा सः उदात्तः भवति। एवं चिकीर्षुः औपगवः इत्यत्र एतौ द्वौ प्रयोगौ प्रत्ययस्वरेण अन्तोदात्तौ भवतः। एकादेशेणादेशयोः तत्र तौ एव उदाहरणौ दधीन्द्रः मधुदकं दध्यत्र मध्वत्र इति इत्येवं रूपौ वर्तेते। यण तत्र दीर्घयणोः एवं तत्र स्वरूपं वर्तते। किन्तु अत्र विचारः प्रवर्तते प्रत्ययस्वर विषये, इह उभयं प्राप्नोति, चिकीर्ष्वर्थम् औपगवार्थम्। कीदृशं समाधानमत्र वर्तते, अत्र चिकीर्षु अर्थं, चिकीर्षुः अर्थम् अत्र किं भवति, चिकीर्ष्वर्थम् एवं औपगवार्थम्। अत्र चिकीर्ष्वर्थम् औपगवार्थम् इत्यत्रापि तथैव। तत्र चिकीर्षुः तत्र चिकीर्षोः अर्थं चिकीर्ष्वर्थम्, औपगवस्य अर्थम् औपगवार्थम्, एवं षष्ठी समासः। अत्र किं भवति, अत्र यणादेशो वा पूर्वं स्यात् अथवा अत्र स्वरो वा पूर्वं स्यात्। अत्र किं करणीयम्, तो अत्र एतस्मिन् स्थलेपि तथैव अत्र बोध्यं वर्तते। अत्रापि बहुव्रीहिसमासः मन्ये अङ्गीकरणीयः, न तु षष्ठी समासः। क्षम्यतां, चिकीर्षुः अर्थः प्रयोजनं यस्य तत् चिकीर्ष्वर्थं, वृक्षः अर्थः प्रयोजनं यस्य तत् वृक्षार्थम्, एवं तत्र स्वरूपं वर्तते। चिकीर्ष्वर्थम् इत्यत्रापि यदा पूर्वं यण् स्यात् अत्र, तर्हि समासान्तोदात्तस्वरूपम् आदाय अत्र यः यण् भवति सः उदात्तस्थानिकः न स्यात्। एवं औगवः इत्यत्रापि उदात्तस्थानिकं तस्य स्वरूपं वकारघटकस्य अकारस्य न स्यात्। किन्तु यदा पूर्वं यण् तत्र यणं प्रवाद्य पूर्वप्रकृतस्वरः क्रियते तर्हि चिकीर्षकः उकारः एव अत्र सतिशिष्टस्वरत्वेन उदात्तः भवति। एवं औपगव इत्यत्र वकारघटकः अकारः अन्ये सर्वे उदात्ताः भवन्ति। फलतः अत्र यणि सति चिकीर्ष्वर्थम् इत्यत्र उदात्तस्थानिकस्य यणः सत्वात् ततः परस्य अर्थ इत्यत्र अनुदात्तस्य अर्थघटकस्य अकारस्य अनुदात्तस्य अत्र स्वरितत्वं भवति। औपगव अर्थमित्यत्रापि किं भवति, एकादेशे सति
अत्र स्वरिते वानिदात्तपदादौ इति सूत्रेण अत्र वैकल्पिकः वैकल्पिकस्य उदात्तत्वस्य स्वरितत्वस्य च स्थिर्भवति एवं रूपेण अत्र समाधानं भवति। एवमेव अग्रे तत्र समासान्त विषय वर्तते। यतोहि भलोपधातु स्वर प्रातिपदिक स्वर प्रत्यय स्वर समासान्त स्वर विषय चिंतनं वर्तते। समासान्त विषय अत्र वर्तते स्वरूपम्। समासान्तोदात्तस्य अवकाशः राजपुरुषः ब्राह्मणकम्बलः अत्र समासस्य इति सूत्रेण अन्तोदात्तता भवति। एकादेश यणादेशयोः स एव अर्थात तत्र मधुकं तद्यत्रादि वर्तते। राजवैद्यर्थं राजवैदीहते अत्र किं करणीयं वर्तते। तो राजवैद्यः अर्थः प्रयोजनं यस्य तत् राजवैद्यर्थं राजवैदी ईहते इति स्वरूपं वर्तते। अत्र राजवैदी इत्यत्र राज्ञः वैदी इति राजवैदी इति षष्ठी समासः वर्तते। ईहते राजवैदी ईहते इत्यत्र ईहते यः वर्तते सः तिङ्गतिङ्गः इति सूत्रेण सर्वानुदात्तः वर्तते। तो राजवैदी इत्यत्र दीघटका यः ईकारः सः समासान्त स्वरेण क्षम्यताम् अत्र समासान्त स्वरेण राजवैदी इति घटकः दी घटकः इकारः उदात्तः वर्तते समासस्य इति सूत्रेण। एवं यदा राजवैदी अर्थम् इति भवति तदा यदा पूर्वम् अस्माभिः अत्र यण् क्रियते तो यणि सति अत्र यण् घटकः यः आकारः सः पूर्वम् अत्र समासान्त स्वरूपी प्राप्नोति अथ च अत्र तत्र यण् अपि प्राप्नोति। पूर्वं किं करणीयं वर्तते यः उभयं प्राप्नोति। तो यदा समासान्त स्वरः पूर्वं क्रियते तदा तस्य उदात्तस्य सत्वात् तत्स्थानिकः यः यण् ततः परस्य अर्थघटकस्य अकारस्य अत्र स्वरिते तत्र उदात्स्वरितेन स्वरितोरुदात्तस्य इति सूत्रेण अत्र उदात्तता स्यात्। किन्तु राजवैदी इत्यत्र स्वरात् प्रागेव अत्र यण् क्रियते तर्हि वैदी शब्दः यः वर्तते सः आद्युदात्तः वर्तते। यतोहि वैदी इत्यत्र वेद इति तत्र वैदी इत्यत्र णिनि प्रत्ययान्तस्य सत्वात् नित्याद्रनित्यम् इति सूत्रेण आद्युदात्तः भवति। फलतः अत्र नकारः अनुदात्तः स्यात् एवं रूपेण तस्य रूपं जायते। अतः अत्र समासान्तस्वरः पूर्वं भवति अनन्तरम् अत्र यणः भवति। तदा उदात्तस्वरितयोर्यणः स्वरितोनुदात्त इति सूत्रेण द्यघटकः यः अकारः अर्थात् वैदी इत्यत्र यणि सति अनन्तरम् अर्थघटकः यः अकारः सः उदात्तः भवति इति तात्पर्यं वर्तते। राजवैदीहिते इत्यत्र तु एवमेव यदा समासान्तस्वरः पूर्वं क्रियते तदा अत्रापि यः यण् तत्र दीर्घः भवति स्वरिते वानुदात्ते पदात् इति सूत्रेण सः उदात्तः भवति। एवं रूपेण एतस्य विचारः अत्र प्रवर्तते। एवमेव एकादेश यणादेशयोः स एव इति तु तत्र तात्पर्यम् अत्र संजातम्। उदात्त निवृत्ति स्वरस्य अवकाश विषये अत्र चिन्तनं वर्तते। अद्यथात्र टुनद समृद्धौ इति धातुः टनर् तत्र टित्वा तत्र नदट् शब्दात् तत्र टकारस्य संज्ञा पृङ्गी भवति। अत्र नद इति शब्दः कुमार इति शब्दः अत्र प्रातिपदिक स्वरेण अन्तोदात्तः भवति। अत्र किं जायते अत्र यदा ङीप् प्रत्ययः भवति तदा अत्र उदात्त निवृत्ति स्वरेण अत्र यः ङीप् ईकारः तस्य उदात्तत्वे सति अत्र नदी घटकः कुमारी घटकः यः इकारः स उदात्तः भवति।
एवमेव अत्र एकादेशेणादेशयोः तत्र यः पूर्वम् उदाहरण विशेषः वर्तते स एव वर्तते अत्रापि। कुमार्यर्थं कुमारीहते इत्यत्र तथैव दोषः अत्र आयाति। अत्र कुमारीहते तथैव अत्र कुमारी शब्दः तत्र ईकारः अत्र उदात्तः वर्तते। ईहते घटकः यः ईकारः सः सर्वानुदात्तः वर्तते। कुमार्यर्थम् इत्यर्थ तथैव कुमारी अर्थः प्रयोजनं यस्य तत् कुमार्यर्थम् अत्र बहुव्रीहि समासः। अत्र पूर्वं चेत् अत्र क्रियते तर्हि तद्रीत्या अत्र किं भवति यणः पूर्वम् अत्र यणः अपि प्राप्तिः भवति अथ च समास तत्र पूर्वप्रतिपत्ति स्वरस्यापि प्राप्तिः भवति। तत्र किं करणीयं भवति पूर्वम् अत्र उदात्त निवृत्ति स्वरस्य स्थितिः भवति अनन्तरम् अत्र तत्र यण् कार्यं भवति तेन कार्यं सिद्ध्यति इति। एवम् एतेषां समेषाम् उदाहरणम् अत्र वर्तते। अयं विषयः आधिक्येन स्वरस्य विषयः वर्तते। समासस्वरस्तत् अनेके स्वरविशेषाः अत्र प्रदर्शिताः। यथा अत्र प्रातिपदिकस्वरस्य विषयः, धातुस्वरस्य विषयः, एवं प्रत्ययस्वरस्य विषयः, एवं समासान्तस्वरस्य विषयः एते एवं भूताः प्रयोगाः वर्तन्ते। तत्र सामान्येन धातुस्वरस्य या स्थितिः वर्तते प्रत्येकं धातुः इति सूत्रेण अन्तोदात्तः भवति। एवं सर्वेपि प्रत्ययाः सामान्येन तत्र आद्युदात्तः भवन्ति। प्रत्ययः आद्युदात्तः इति स्वरूपं वर्तते। प्रातिपदिकानि भिषोन्तोदात्तः इति सूत्रेण सर्वाणि अन्तोदात्तानि भवन्ति इति सामान्येन एतस्य स्वरूपं वर्तते। अन्यत्रापि तत्र प्रत्ययस्वरविषये विशेषतः चिन्तनं प्रत्ययस्वरप्रक्रियायाम् अत्र तत्र स्वरप्रकरणे सम्यक्तया विवेचनं वर्तते। कथं भूताः के प्रत्ययाः ते सर्वानुदात्तः न भवन्ति अद्युदात्तः न भवन्ति इति विषये चिन्तनं तत्र वर्तते। अतः तद्विषये सर्वैः तत्र तत्प्रकरणं द्रष्टव्यं वर्तते। एवमेव अद्य विचारः सञ्जायते। अग्रे तस्य विषये पुनः वयं श्वः चिन्तनं करिष्यामः। अद्य अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।